श्रीमद्भागवतम् 8வது स्कन्दम् 5வது अध्यायम्। अथ पञ्चमोऽध्यायः। श्रीशुक उवाच राजन्नुदिते मे तद्धे हरे कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवतं त्वन्तरं शृणु। पञ्चमो रैवतो नाम मनुस्तामससोदरः बलिविन्ध्यादयस्तस्य सुता अर्जुनपूर्वकाः विभुरेन्द्रसुरगणा राजन् भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाह्वादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठै सुरसत्तमैः तयो स्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं वैकुण्ठकल्पितो येन लोको लोकनमस्कृतः रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया तस्यानुभावकथितो गुणाश परमोदयाः भौमान् रेणोन्स विममेयो विष्णोर्वर्णयेद्गुणान् षष्ठस्य चक्षुषे पुत्र चाक्षुषो नाम वै मनुः पूरुपूरुषसुद्युम्न प्रमुखा चाक्षुषात्मजाः इन्द्रो मन्द्रद्रुमस्तत्र देवा आप्यादयो गणाः मुनयस्तत्र वै राजन् हविष्मद्विरकादयः तत्रापि देवसम्भूत्यां वैराजस्याभवत्सुतः अजितो नाम भगवान् अंशेन जगतपतिः पयोधिं येन निर्मथ्य सुराणां साधिता सुधा भ्रममाणो अम्बसि धृत कूर्मरूपेण मन्दरः। राजोवाच यथा भगवता ब्रह्मन्मथिता क्षीरसागरः यदर्थं वा यतश्चाद्रिं दधाराम्बुचरात्मना यथामृतं सुरैः प्राप्तं किञ्चान्यदभवत् ततः एतद्भगवतः कर्म वदस्व परमाद्भुतम् त्वया सङ्कथ्यमानेन महिम्ना सात्वतां पतेः नातितृप्यति मे चित्तं सुचिरं तापतापितम्। सूत उवाच सम्पृष्टो भगवानेवं द्वैपायनसुतो द्विजाः अभिनन्द्य हरिर्वीर्यम् आभ्याचष्टुं प्रचक्रमे। श्रीशुक उवाच यदा युद्धे असुरैर्देवा बाध्यमानाश्रितायुधैः गदासवो निपतिता नोत्तिष्ठेरन् स्म भूयशः यदा दुर्वाससशापात् सेन्द्रो लोकास्त्रयो नृप निश्रिकाशाभवंस्तत्र नेषुरिज्यादयः क्रियाः निशाम्यैतैत्सुरगणा महेन्द्रवरुणादयः नाद्य गच्छन् स्वयं मन्त्रे मन्त्रयन्तो विनिश्चयम् ततो ब्रह्मसभं जग्मुर्मेरोर्मूर्धनि सर्वशः सर्वं विज्ञापयं चक्रो प्रणता परमेष्टिने स विलोक्येन्द्रवाय्वादीन् निसत्त्वान् विगतप्रभान् लोकान् अमङ्गलप्रायान् सुरान् यथा विभुः समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्पुल्लवदनो देवान् स भगवान् परः अहं भवो यूयमतो असुरादयो मनुष्यतिर्भद्रुमघर्मजातयः यस्यावतारां शकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययम्
न यस्य वध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्षः अतापि सर्गस्थितिसंयमार्थं दत्ते रजसत्त्वतमांसि काले अयं च तस्य स्थितिपालनक्षणः सत्त्वं जुषाणस्य भवाय देहिनाम् तस्मात् व्रजाम शरणं जगद्गुरुं स्वानां स नो दास्यति शंसुरप्रियः। श्रीशुक उवाच इत्याभाष्य सुरान् भेदा सह देवैररिन्दम अजितस्य पतं साक्षात् जगाम तमसः परम् तत्र दृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रुत दैवीभिर्गीर्भिस्त्ववहितेन्द्रियः। ब्रह्मोवाच अवक्रियं सत्यमनन्तमाद्यं गुहाशयं निष्कलमप्रतर्क्यम् मनो अग्रयाणं वचसा निरुक्तं नमामहे देववरं वरेण्यम् विपश्चितं प्राणमनोधियात्मनाम् अर्थेन्द्रियाभासमनिद्रमव्रणम् छायातपो यत्र न कृद्रपक्षो तमक्षरं खं त्रियुगं व्रजामहे अजस्य चक्रं त्वजयेर्यमाणं मनोमयं पञ्चदशारमाशु त्रिनाभिविद्योच्चलमष्टनेमि यदक्षमाहुस्तमृतं प्रपद्ये य एकवर्णं तमसः परं ततर्लोकमव्यक्तमनन्तपारम् आशाञ्चकारोपसुपर्णं येनम् उपासते योगरतेन धीराः न यस्य कर्षादितर्तिमायां यया जनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमाम भूतेषु समं चरन्तम् इमे वयं यत्प्रिययैव तन्वा सत्त्वेन सृष्टा बहिरन्तराविः गतिं न सूक्ष्मां ऋषयश्च विद्महे कुतो सुराध्या इतरप्रधानाः पादो मह्यं स्वकृतैव यस्य चतुर्विधो यत्र हि भूतसर्गः स वै महापुरुष आत्मतन्त्रः प्रसीदतां ब्रह्ममहाविभूतिः अम्बस्त यद्रेत उदारवीर्यं सिद्ध्यन्ति जीवन्त्युत वर्धमानाः लोकाश्रयोथा किल लोकपालाः प्रसीदतां ब्रह्ममहाविभूतिः सोमं मनो यस्य समामनन्ति दिवौकसां वै बलमन्द आयुः ईशो नघानां प्रजनप्रजानां प्रसीदतां न स महाविभूतिः अग्निर्मुखं यस्य तु जातवेदा जातक्रियाकाण्डनिमित्तजन्म अन्तः समुद्रेऽनुपचन् स्वधातून् प्रसीदतां न स महाविभूतिः यक्षक्षुरासीत्तरणिर्देवयानं त्रयीमयो ब्रह्मण एष धिष्ण्यं द्वारं च मुक्तेरमृतं च मृत्युः प्रसीदतां न स महाविभूतिः प्राणदभूत्यस्य चराचराणां प्राणः सहो बलमोजश्च वायुः अन्वाश्मस्मराजमिवानुगावयं प्रसीदतां न स महाविभूतिः श्रोत्रादिशो यस्य हृदयस्य खानि प्रजञ्जिरेखं पुरुषस्य नाभ्याः प्राणेन्द्रियात्मासु शरीरकेतं प्रसीदतां न स महाविभूतिः बलान् महेन्द्रस्त्रिदशा प्रसादान् मन्योर्गिरिशो दिशनात् विरिञ्चः खेभ्यश्च छन्दांसि ऋषयो मेध्रतकः
प्रसीदतां नः स महाविभूतिः श्रीर्वक्षस्य पितरश्चयासन् धर्मस्तनादितरभृष्टतोऽभूत् ध्यौर्यस्य शीर्ष्णोऽप्सरसो विहारात् प्रसीदतां नः स महाविभूतिः विप्रो मुखं ब्रह्मचर्यस्य गुह्यं राजन्य आसीत् भुजयोर्बलं च ऊर्वोर्विडोजोऽङ्घ्रिरवेदशूद्रौ प्रसीदतां नः स महाविभूतिः लोभोधरात् प्रीतिरुपर्यभूद् त्युतिर्नस्तपशव्यस्पर्शेन कामः भ्रुवोर्यमपक्ष्मभवस्तु कालः प्रसीदतां नः स महाविभूतिः द्रव्यं वयकर्म गुणान् विशेषं यद्योगमाया विहितान् वदन्ति यद्धुर्विभाव्यं प्रबुधापबाधं प्रसीदतां नः स महाविभूतिः नमोऽस्तु तस्मा उपशान्तशक्तये स्वाराज्यलाभप्रतिपूरितात्मने गुणेषु मायारचितेषु वृद्धिभिर्न सज्जमानाय नभस्वधूतये स त्वं नो दर्शयात्मानम् असमत्करणगोचरं प्रपन्नानां दितृक्षूणां सस्मितं ते मुखाम्बुजम् तैस्ते स्वेच्छाधृते रूपे काले काले स्वयं विभो कर्म दुर्विषहं यन्नो भगवांस्तत्करोति क्लेशभूर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयोर्तानां न तथैवार्पितं त्वयि नावमकर्मकल्पोऽपि विफलायेश्वरार्पितः कल्पते पुरुषस्यैष स ह्यात्मा दयितो हितः यदा हि स्कन्धशाखानां तरोर्मूलावशेषणम् एवमाराधनं विष्णो सर्वेषामात्मनश्च हि नमस्तुभ्यमनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्त्वस्थाय च साम्प्रतम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।